ईशानां जगतोऽस्य वेङ्कटपतेर्विष्णोः परां प्रेयसी तद्वक्षस्थलनित्यवासरसिकां तत्क्षान्तिसंवर्धिनीं पद्मालङ्कृतपाणिपल्लवयुगां पद्मासनस्थां श्रियम् वात्सल्यादिगुणोज्ज्वलां भगवती वन्दे जगन्मातरम्। पद्मावती पाहि अलमेल् मंगा, पद्मनाभ प्रिया अलमेल् मंगा, पद्मोद्भवा पाहि अलमेल् मंगा, पद्मालया पाहि अलमेल् मंगा, अलमेल् मंगा। पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रनु यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्या अन्देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै बह्वीस्तनुवो वीतपृष्ठाः दयामदन्तस्सधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनीतां बृहद्भिः सवितस्त्रिभिः परिशिष्टैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति
ऋषिभिः सम्भृतगं रसं सर्वगं सपूतमश्नाति स्वदितं मातरिश्वना पावमानीर्यो अध्येति ऋषिभिः सम्भृतगं रसं तस्मै सरस्वती दुहे क्षीरगं सर्पिर्मधूदकं पावमानी स्वस्त्ययनीः सुदुघा हि पयस्वतीः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवैः समाभृताः पावमानी स्वस्त्ययनीः सुदुघा हि घृतश्रुतः ऋषिभिः सम्भृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं शतोद्यामगं हिरण्मयं तेन ब्रह्मविदो वयं पूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीक्ष्य यमो राजा अप्रमृणाभिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु भूर्भुवः सुवः तच्छंयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 दृष्टिं संभरामि सुसंभृता या जाता ओषधयः देवेभ्यस्त्रियुगं पुरा तासां पर्पराध्यासं परिस्तरमाहरन् अपां मेध्यं यज्ञियं सदेवगं शिवमस्तु मे आच्छेत्तावो मारिषं जीवानि शरदः शतम् अपरिमितानां परिमिताः सन्नह्ये सुकृतायकम् एनो मानिगाङ्कतमच्छनाहं पुनरुत्थाय बहुला भवन्तु सकृदाच्छिन्नं परिहिरोर्नामृदु स्योनं पितृभ्यस्त्वा भराम्यहम् अस्मिन् सीदन्तु मे पितरः सौम्याः पितामहाः प्रपितामहाश्चानुगैः सह त्रिवृत्पलाशे दर्भः यान् प्रादेशसम्मितः यज्ञे पवित्रं पोतृतमं पयोहव्यं करोतु मे इमौ प्राणापानौ यज्ञस्याङ्गानि सर्वशः आप्याययन्तौ सञ्चरतां पवित्रे हव्यशोधने
पवित्रे स्थो वैष्णवी वायुर्वां मनसा पुनातु अयं प्राणश्च पानश्च यजमानमपि गच्छतां यज्ञे ह्यभूतां पोतारौ पवित्रे हव्यशोधने त्वया वेदिं विविदुः पृथिवीं त्वया यज्ञो जायते विश्वदानिः अच्छिद्रं यज्ञमन्वेषि विद्वान् त्वया होता सन्तनोत्यर्धमासान् त्रयस्त्रिगुंशोऽसि तन्तूनां पवित्रेण सहागहि शिवे यगं रज्जुरभिधानी अग्नियामुपसेवताम् अप्रस्रगंसाय यज्ञस्य मुखे उपदधाम्यहं पशुभिः सन्नीतं बिभृताम् इन्द्राय श्रुतं दधि उपवेशोऽसि यज्ञाय त्वां परिवेशमधारयन् इन्द्राय हविः कृण्वन्तः शिवः शग्मो भवासिनः अमृन्मयं देवपात्रं यज्ञस्यायुषि प्रयुज्यतां तिरः पवित्रमतिनीताः आपोधारयमातिगुः देवेन सवित्रोत्पूताः वसोः सूर्यस्य रश्मिभिः गान्दोह पवित्रे रज्जुं सर्वापात्राणि शुन्धत एता आचरन्ति मधुमद्दुहानाः प्रजापतिर्यशसो विश्वरूपाः बह्वीर्भवन्तीरुपजायमानाः इह व इन्द्रो रमयतु गावः पूषास्थ अयक्ष्मावः प्रजया सगं सृजामि रायस्पोषेण बहुला भवन्तीः ऊर्जं पयः पिन्वमाना घृतं च जीवो जीवन्तीरुपवस्सदेयं यौश्चेमं यज्ञं पृथिवी च सन्दुहातां धाता सोमेन सह वातेन वायुः यजमानाय द्रविणं दधातु उत्सन्दुहन्ति कलशं चतुर्बिलम् इडा देवीं मधुमतीगं सुवर्विदं तदिन्द्राग्निजिन्वतगं सूनृतावत् तद्यजमानममृतत्वे दधातु कामधुक्षः प्रणो ब्रूहि इन्द्राय हविरिन्द्रियम् अमूयस्यान् देवानां मनुष्याणां पयोहितं बहुदुग्धीन्द्राय देवेभ्यः हव्यमाप्यायतां पुनः वत्सेभ्यो मनुष्येभ्यः पुनर्दोहाय कल्पतां यज्ञस्य सन्ततिरसि यज्ञस्य त्वा सन्ततिमनुसन्तनोमि अधस्तमसि विष्णवे त्वा यज्ञायापि दधाम्यहम् अद्भिररिक्तेन पात्रेण याः पूताः परिशेरते अयं पयः सोमं कृत्वा स्वां योनिमपि गच्छतु पर्णवल्कः पवित्रम् सौम्यः सोमाद्धिनिर्मितः इमौ पर्णं च दर्भं च देवानागं हव्यशोधनौ प्रातर्वेषाय गोपाय विष्णो हव्यगं हि रक्षसि उभावग्नि उपस्तृणते देवता उपवसन्तु मे अहं ग्राम्यानुपवसामि मह्यं गोपतये पशून् देवा देवेषु पराक्रमध्वं प्रथमाद्वितीयेषु द्वितीयास्तृतीयेषु त्रिरेकादश इहमावत इदगं शकेयं यदिदं करोमि आत्मा करोत्वात्मने इदं करिष्ये भेषजम् इदं मे विश्वभेषजा अश्विना प्रावतं युवम् इदमहगं सेनाया अभीत्वर्यै मुखमपोहामि सूर्यज्योतिर्विभाहि महत इन्द्रियाय आप्यायतां घृतयोनिः अग्निर्हव्यानुमन्यतां खमङ्क्ष्वत्वचमङ्क्ष्व स्वरूपं त्वा वसुविदं पशूनां तेजसा अग्नये जुष्टमभिघारयामि स्योनन्ते सदनं करोमि घृतस्य धारया सुषेवं कल्पयामि तस्मिन् संसीदामृते प्रतिष्ठा व्रीहीणां मेधसुमनस्य मानः आर्द्रः प्रथस्नुर्भुवनस्य गोपाः श्रुत उत्स्नातिजनितामतीनां यस्त आत्मा पशुषु प्रविष्टः देवानां
पिष्ठामनुयो वितस्थे आत्मन्वान् सोमघृतवाणिः भूत्वा देवान् गच्छसुवर्विन्द यजमानाय मह्यम् इराभूतिः पृथिव्यैरसोमोत्क्रमीत् देवाः पितरः पितरो देवाः योऽहमस्मि ससनियजे यस्यास्मिनतमन्तरेमि स्वं म इष्टग् स्वं दत्तं स्वं पूर्तग् स्वग् श्रान्तं स्वगं हुतं तस्य मेऽग्निरुपद्रष्टा वायुरुपश्रोता आदित्योऽनुख्याता यौः पिता पृथिवी माता प्रजापतिर्बन्धुः य एवास्मि ससनियजे मा भेर्मा संविक्था मा त्वाहि गुंसिषं मा ते तेजोपक्रमीत् भरतमुद्धरे मनुषिञ्च अवदानानि ते प्रत्यवदास्यामि नमस्ते अस्तु मा माहि गुंसीः यदवदानानि ते वद्यन् विलोमाकारुषमात्मनः आज्येन प्रत्यनज्ञेन तत्त आप्यायतां पुनः अज्यायो यवमात्रात् आव्याधात् कृत्यतामिदं मारूरुपामयज्ञस्य शुद्धग् स्विष्टमिदगं हविः मनुना दृष्टां घृतपदीं मित्रावरुणसमीरितां दक्षिणार्धादसंभिन्दन् अवद्याम्येकतो मुखाम् इडे भागञ्जुषस्वनः जिन्वगा जिन्वार्पतः तस्या अस्ते भक्षिवाणस्याम सर्पात्मानः सर्पगणाः वृद्धपिन्वस्व ददतो मे माक्षायि कुर्वतो मे मोपदसत् दिशां क्लिप्तिरसि दिशो मे कल्पन्तां मे दिशः दैवी इश्च मानुषीश्च अहोरात्रे मे कल्पेताम् अर्धमासा मे कल्पन्ताम् मासा मे कल्पन्ताम् ऋतवो मे कल्पन्ताम् संवत्सरो मे कल्पताम् तृप्तिरसि कल्पतां मे आशानान् त्वाशापालेभ्यः चतुर्भ्यो अमृतेभ्यः इदं भूतस्याध्यक्षेभ्यः विधेम हविषा वयं भजतां भागी भागं मा भागो भक्त निरभागं भजामः अपस्मिन्वा ओषधीर्जिन्वा विपात्पाहि चतुष्पादव दिवो वृष्टिमेरय ब्राह्मणानामिदगं हविः सौम्यानागं सोमपीथिना निर्भक्तो ब्राह्मणः ब्राह्मणस्यास्ति समन्तां बर्हिर्हविषा घृतेन समादि अमिन्द्रेण विश्वेभिर्देवेभिरन्ता दिव्यन्नभो गच्छतु यत्स्वाहा इन्द्राणीवा विधवा भूयासम् अदितिरिव सुपुत्रा अस्थूरित्वा गार्हपत्य उपनिषदे सुप्रजास्त्वाय सम्पत्नीपत्या सुकृतेन गच्छताम् यज्ञस्य युक्तौ धुर्या बभूता सञ्जानानौ विजहतामरातीः दिविज्योतिरजरमारभेताम् दशते तनुवो यज्ञयज्ञियाः ताः प्रीणातु यजमानो धृतेन नारिष्ठयोः प्रशिशमीडमानः देवाना दैव्येऽपि यजमानो मृतोऽभूत् यं वा अन्ते वा अकल्पयन् ऊर्जो भागगं शतक्रतो एतद्वान्तेन प्रीणानि तेन तृप्यतमगं हहौ अहं देवानागं सुकृतामस्मि लोके ममेदमिष्टन्न मिथुर्भवाति अहं नारिष्ठावनुयजामि विद्वान् यदा अभ्यामिन्द्रो अदधात् भागधेयम् अदारथर्भवत देव सोम अस्मिन् यज्ञे मरुतो मृडता वृषभं वाजिनं वयं प्रवासंयजामहे सनोदोहतागं सुवीर्यं राजस्पोषगं सहस्रिणं
प्राणाय सुराधसे पूर्णमासाय स्वाहा अमावास्या सुभगा सुषेवा धेनुरिव भूय आप्यायमाना सानो दोहता वीर्यं राजस् अपानाय सुराधसे अमावास्यायै स्वाहा अभिस्त्रिणीहि परिधेहि वेदिं झामिं माहि गुंसीरमुयाशयाना पोदृषदना हरिताः सुवर्णाः निष्का इमे यजमानस्य ब्रध्ने परिस्तृणीत परिधत्ताग्निं परिहितोऽग्निर्यजमानं भुनक्तु अपागं रस ओषधीनागं सुवर्णः निष्का इमे यजमानस्य सन्तुका मधुघाः अमुत्रामुष्मिन् लोके भूपते भुवनपते महतो भूतस्य पते ब्रह्माणं त्वा वृणीमहे अहं भूपतिरहं भुवनपतिः अहं महतो भूतस्य पतिः देवेन सवित्रा प्रसूत आर्त्विज्यं करिष्यामि देवसवितरे तन्त्वा वृणते बृहस्पतिं दैव्यं ब्रह्माणं तदहं मनसे प्रब्रवीमि मनो गायत्र्यै गायत्री त्रिष्टुभे त्रिष्टुब्जगत्यै जगत्यनुष्टुभे अनुष्टुप्पङ्क्त्यै पङ्क्तिः प्रजापतये प्रजापतिर्विश्वेभ्यो देवेभ्यः विश्वे देवा बृहस्पतये बृहस्पतिर्ब्रह्मणे ब्रह्मभूर्भुवः सुवः बृहस्पतिर्देवानां ब्रह्मा अहं मनुष्याणां बृहस्पते यज्ञं गोपाय इदं तस्मै हर्म्यं करोमि यो वो देवाश्चरति ब्रह्मचर्यं मेधावी दिक्षु मनसा तपस्वी अन्तर्दूतश्चरति मानुषीषु चतुष्शिखण्डा युवतिः सुपेशाः घृतप्रतीका भुवनस्य मध्ये मर्मृज्यमाना महते सौभगाय मह्यन्धुक्ष्वयजमानाय कामान् भूमिर्भूत्वा महिमानं पुपोषा ततो देवी वर्धयते पयागुंसि यज्ञिया यज्ञं विचयन्ति शञ्च ओषधीराप इह शक्वरीश्च यश्च वाचा यो ब्रह्मणा कर्मणा द्वेष्टि देवाः यश्रुतेन हृदयेनेष्णता च तस्येन्द्रवज्रेण शिरश्छिनद्मि ऊर्णामृतप्रथमानग्स्योनं देवेभ्यो जुष्टगं सदनाय बर्हिः सुवर्गे लोके यजमानगं हि धेहि मान्नागस्य पृष्ठे परमे व्योमन् चतुष्शिखण्डा युवतिः सुपेशाः घृतप्रतीका वयुना निवस्ते सा स्तीर्यमाना महते सौभगाय सा मे धुक्ष्वयजमानाय कामान् शिवा च मे शग्मा चैधि स्योना च मे सुषदा चैधि ऊर्जस्वती च मे पयस्वती चैधि इशमूर्जं मे पिन्वस्व ब्रह्मतेजो मे पिन्वस्व क्षत्रमोजो मे पिन्वस्व इशं पुष्टिं मे पिन्वस्व आयुरन्नाद्यं मे पिन्वस्व प्रजां पशून् मे पिन्वस्व अस्मिन् यज्ञ उपभूय इन्नु मे अविक्षोभाय परिधीं दधामि धर्ता धरुणो धरीयान् अग्निर्द्वेषागंसि निरितोऽनुदातै इच्छिनद्विधृतिभ्यागं सपत्नान् जातान् भ्रातृव्यान् ये च जनिष्यमानाः इशो यन्त्राभ्याम् इधमाम्येनान् अहग्गस्वानामुत्तमोऽसानि देवाः इशो यन्त्रे नुदमाने अरातिम् विश्वं पाप्मानममतिं दुर्मरायुं सीदन्ति देवी सुकृतस्य लोके धृती इस्थो विधृती स्वधृती प्राणान् मयि धारयतं प्रजां मयि धारयतं
पशून्मयि धारयतम् अयं प्रस्तर उभयस्य धर्ता धर्ता प्रयाजानामुतानुयाजानाम् सदाधारसमिधो विश्वरूपाः तस्मिन् सृचो अध्यासादयामि आरोहपथो जुहुदे भयानान् यत्र ऋषयः प्रथमजाये पुराणाः हिरण्यपक्षाजिरा संहृताङ्गा अहासिमा सुकृतां यत्र लोकाः अवाहं बाध उपभृता सपत्नान् जातान् भ्रातृव्यान् ये च जनिष्यमानाः दोहै यज्ञगं सुदुघामिव धेनुम् अहमुत्तरो भूयासम् अधरे मत्सपत्नाः यो मा वाचा मनसा दुर्मरायुः हृदारातीयादभिदासदग्ने इदमस्य चित्तमधरं ध्रुवायाः अहमुत्तरो भूयासम् अधरे मत्सपत्नाः ऋषभोऽसि शाक्वरः घृताचीनागुं सूनुः प्रियेण नाम्ना प्रिये सदसि सीद स्यो नो मे सीद सुषदः पृथिव्यां प्रथयि प्रजया पशुभिः सुवर्गे लोके दिवि सीद पृथिव्यामन्तरिक्षे अहमुत्तरो भूयासम् अधरे मत्सपत्नाः यज्ञस्थालीघृतस्य पूर्णा अच्छिन्नपया शतधार उत्सः मारुतेन शर्मणा दैव्येन यज्ञोऽसि सर्वतः श्रितः सर्वतो मां भूतं भविष्यच्छ्रयताम् शतं मे सन्त्वाशिषः सहस्रं मे सन्तु सूनृताः इरावतीः पशुमतीः प्रजापतिरसि सर्वतः श्रितः सर्वतो मां भूतं भविष्यच्छ्रयताम् शतं मे सन्त्वाशिषः सहस्रं मे सन्तु सूनृताः इरावतीः पशुमतीः इदमिन्द्रियममृतं वीर्यम् अनेनेन्द्राय पशवो चिकित्सन् तेन देवा अवतोपमाम् इहेशमूर्जं यशः सह ओजः सनेयं श्रितं मयि श्रयताम् यत्पृथिवीमचरत्तत्प्रविष्टम् येनासिञ्छद्बलमिन्द्रे प्रजापतिः इदं तच्छुक्रं मधुवाजिनीवत् येनोपरिष्टादधिनोन्महेन्द्रं दधिमान् धिनोतु अयं वेदः पृथिवीमन्वविन्दत् गुहासतीं गहने गह्वरेषु सविन्दतु यजमानाय लोकम् अच्छिद्रं यज्ञं भूरि कर्मा करोतु अयं यज्ञः समसदद्धविष्मान् रचासां नायजुषा देवताभिः तेन लोकान् सूर्यवतो जयेम इन्द्रस्य सख्यममृतत्वमस्यां यो नः कनीय इह कामयातै अस्मिन् यज्ञे यजमानाय मह्यम् अपतमिन्द्राग्निभुवनान् उदेताम् अहं प्रजां वीरवतीं विदेय अग्ने वाजजित् वाजन्त्वा सरिष्यन्तं वाजञ्जेष्यन्तं वाजिनं वाजजितं वाजजित्यायै सम्मार्ज्मि अग्निमन्नादमन्नाद्याय उपहूतो द्यौः पिता उपमाद्यौः पिता ह्वयताम् अग्निराग्निध्रात् आयुषे वर्चसे जीवात्वै पुण्याय उपहूता पृथिवी माता उपमां माता पृथिवी ह्वयताम् अग्निराग्निध्रात् आयुषे वर्चसे जीवात्वै पुण्याय मनोज्योतिर्जुषतामाज्यम् इच्छिन्नै यज्ञगं समिमं दधातु बृहस्पतिस्तनुतामिमन्नः विश्वे देवा इह मादयन्ताम् यन्ते अग्न आवृश्चामि अहं वा क्षिपितश्चरन् प्रजाञ्च तस्य मूलञ्च नीचैर्देवा निवृश्चत अग्नेयो नोऽभिदासति समानो यश्च निष्ट्यः विद्मस्येव प्रक्षायतः मातस्योच्छेषि किञ्चन यो मां द्वेष्टि जातवेदः
यञ्चाहन्वेष्मि यश्च मां सर्वागस्तानग्ने सन्दः यागिश्चाहन्वेष्मि ये च माम् अग्ने वाजजित् वाजन्त्वासथर्वागं सं वाजञ्जिविवागं सं वाजिनं वाजजितं वाजदित्याये सम्मार्ज्मि अग्निमन्नादमन्नाद्याय वेदिर्बरिः श्रुतगं हविः युध्नः परिधयः सृजः आज्यं यज्ञरुचो यजुः याज्याश्रमषट्काराः सम्मे सन्नतयो नमन्तां युध्नसन्नहने हुते दिवः खीलोपततः पृथिव्या अध्युत्थितः तेन सहस्रकाण्डेन विशन्तगं शोचयामसि विशन्मे बहुशोचतु ओषधेमो अहगं शुचं यज्ञनमस्ते यज्ञ नमो नमश्च ते यज्ञ शिवेन मे सन्तिष्ठस्व स्योनेन मे सन्तिष्ठस्व सुभूतेन मे सन्तिष्ठस्व ब्रह्मवर्चसेन मे सन्तिष्ठस्व यज्ञस्यर्धिमनुसन्तिष्ठस्व उपते यज्ञ नमः उपते नमः उपते नमः त्रिष्फलीक्रियमाणानां योऽन्यङ्गो अवशिष्यते रक्षसां भागधेयम् आपस्तत्प्रवहतादितः उलूखले मुसले यच्चशूर्वे आशिश्लेषदृशदि यत्कपाले अवपृषो विपृशः संयजामि विश्वे देवा हविरिदञ्जुषन्ताम् यज्ञेया विपृशः सन्ति बह्वीः अग्नौ ताः सर्वाः स्विष्टाः सुहुता जुहोमि उद्यन्नद्यमित्रमहः सपत्ना अन्मे अनीनशः दिवैनान् विद्युता जहि निम्राचन्नधरान् कृधि उद्यन्नद्य विनो भज पिता पुत्रेभ्यो यथा दीर्घायुत्वस्य हेशिषे तस्य नो देहि सूर्य उद्यन्नद्यमित्रमहः आरोहन्नुत्तरान् दिवं हृद्रोगं मम सूर्य हरिमानं च नाशय शुकेषु मे हरिमानं रोपणाकासु दध्मसि अथो हारिद्रवेषु मे हरिमानं निदध्मसि उदगादयमादित्यः विश्वेन सहसा सह विशन्तं मम रन्धयन् मो अहन्विशतो रथं यो नः शपादशपतः यश्च नः शपतः शपात् उषाश्च तस्मै निमृक्ष सर्पं पापगं समूहता यो नः सपत्नो योरनः मर्तोऽभिदासति देवाः युध्मस्येव प्रक्षायतः नातस्योच्छेषि किञ्चन अवसृष्टः परापत शरो ब्रह्मसगंशितः गच्छामित्रान् प्रविश महिषां कञ्चनोच्छिषः सक्षेदं पश्य विभक्तरिदं पश्य नाकेदं पश्य रमतिः पनिष्ठा ऋतं वरिशिष्ठम् अमृतायान्याहुः सूर्यो वरिष्ठो अक्षभिर्बिभाति अनुद्या वा पृथिवी देवपुत्रे दीक्षासि तपसो योनिः तपोसि ब्रह्मणो योनिः ब्रह्मासि क्षत्रस्य योनिः क्षत्रमस्यर्तस्य योनिः ऋतमसि भूरारभे श्रद्धां मनसा दीक्षां तपसा विश्वस्य भुवनस्याधिपत्नीं सर्वे कामा यजमानस्य सन्तु वातं प्राणं मनसान् वारभामहे प्रजापतिं यो भुवनस्य गोपाः स नो मृत्योस्त्रायता पात्वगंहसः ज्योग्जीवा जरामशीमहि इन्द्रशाक्वरगायत्रीं प्रपद्ये तान्ते युनज्मि इन्द्रशाक्वरत्रिष्टुभं प्रपद्ये तान्ते युनज्मि इन्द्रशाक्वरजगतीं प्रपद्ये
तान्ते युनज्मि इन्द्रशाक्वरानुष्टुभं प्रपद्ये तान्ते युनज्मि इन्द्रशाक्वरपङ्क्तिं प्रपद्ये तान्ते युनज्मि आहं दीक्षामरुहमृतस्य पत्नीं गायत्रेण छन्दसा ब्रह्मणा च ऋतगुं सत्ये धायि सत्यमृते धायि ऋतं च मे सत्यं च भूतां ज्योतिरभूभगं सुवरगमं सुवर्गं लोकन्नाकस्य पृष्ठं ब्रध्नस्य पिष्टपमगमं पृथिवी दीक्षा तयाग्निर्दीक्षया दीक्षितः ययाग्निर्दीक्षया दीक्षितः तया आत्वा दीक्षया दीक्षयामि अन्तरिक्षं दीक्षा तया वायुर्दीक्षया दीक्षितः यया वायुर्दीक्षया दीक्षितः तया आत्वा दीक्षया द्यौर्दीक्षा तयादित्यो दीक्षया दीक्षितः ययादित्यो दीक्षया दीक्षितः तया आत्वा दीक्षया दीक्षयामि दिशो दीक्षा तया चन्द्रमा दीक्षया दीक्षितः यया चन्द्रमा दीक्षया दीक्षितः तया आत्वा दीक्षया दीक्षयामि आपो दीक्षा तया वरुणो राजा दीक्षया दीक्षितः यया वरुणो राजा दीक्षया दीक्षितः तया आत्वा दीक्षया दीक्षयामि ओषधयो दीक्षा तया सोमो राजा दीक्षया दीक्षितः यया सोमो राजा दीक्षया दीक्षितः तया आत्वा दीक्षया दीक्षयामि वाग्दीक्षा तया प्राणो दीक्षया दीक्षितः यया प्राणो दीक्षया दीक्षितः तया आत्वा दीक्षया दीक्षयामि पृथिवी त्वा दीक्षमानमनुदीक्षताम् अन्तरिक्षं त्वा दीक्षमानमनुदीक्षताम् द्यौस्त्वा दीक्षमानमनुदीक्षताम् दिशस्त्वा दीक्षमानमनुदीक्षन्ताम् आपस्त्वा दीक्षमानमनुदीक्षन्ताम् ओषधयस्त्वा दीक्षमानमनुदीक्षन्ताम् वाक्त्वा दीक्षमानमनुदीक्षताम् ऋचस्त्वा दीक्षमानमनुदीक्षन्ताम् सामानित्वा दीक्षमानमनुदीक्षन्ताम् यजोगुंषित्वा दीक्षमानमनुदीक्षन्ताम् अहश्चरात्रिश्च कृषिश्च वृष्टिश्च त्विषिश्च पचितिश्च आपश्चौषधयश्च ऊर्जसूनृता च तास्त्वा दीक्षमानमनुदीक्षन्ताम् स्वेदक्षेदक्षपिते हसीद देवानागं सुम्नो महते रणाय स्वासस्थस्तनुवा संविशस्व पिते वैधिसो नव आसुषेवः शिवो मा शिवमाविश सत्यं म आत्मा श्रद्धा मे क्षितिः तपो मे प्रतिष्ठा सवितृप्रसूता मा दिशो दीक्षयन्तु सत्यमस्मि अहं त्वदस्मि मदसि त्वमेतत् ममासि योनिस्तव योनिरस्मि ममैव सन्वह हव्यान्यग्ने पुत्रः पित्रे लोककृज्जातवेदः आजुह्वानः सुप्रतीकः पुरस्तात् अग्ने स्वाञ्योनिमासीदसाध्या अस्मिन् सधस्थे अध्युत्तरस्मिन् विश्वे देवा यजमानश्च सीदत एकमिषे विष्णुस्त्वान्वेतु द्वे ऊर्जे विष्णुस्त्वान्वेतु त्रीणि व्रताय विष्णुस्त्वान्वेतु चत्वारि मायो भवाय विष्णुस्त्वान्वेतु
पञ्चपशुभ्यो विष्णुस्त्वान्वेतु षड्रायस्पोषाय विष्णुस्त्वान्वेतु सप्तभ्यो होत्राभ्यो विष्णुस्त्वान्वेतु सखायः सप्तपदा अभूमा सख्यन्ते गमेयं सख्यात्ते मायोषं सख्यान्मे मायोष्ठाः सासि सुब्रह्मण्ये तस्यास्ते पृथिवीपादः सासि सुब्रह्मण्ये तस्यास्तेऽन्तरिक्षं पादः सासि सुब्रह्मण्ये तस्यास्ते द्यौः पादः सासि सुब्रह्मण्ये तस्यास्ते दिशः पादः परोरजास्ते पञ्चमः पादः सा न इषमूर्जन्धुक्ष्वा तेज इन्द्रियं ब्रह्मवर्चसमन्नाद्यं विमिमे त्वापयस्वती देवानां धेनुगुं सुदुघामनपस्फुरन्ति इन्द्रः सोमं पिबतु क्षेमो अस्तु नः इमान्नराः कृणुत वेदिमेत्य वसुमतीगं रुद्रवतीमादित्यवतीं वर्ष्मन् दिवः नाभापृथिव्याः यथा यं यजमानो नरिष्येत् देवस्य सवितुः सवे चतुष्शिखण्डा युवतिः सुपेशाः घृतप्रतीका भुवनस्य मध्ये तस्यागं सुपर्णावधियौ निविष्टौ तयोर्देवानामधिभागधेयम् अपजन्यं भयन्नुद अपचक्राणि वर्तय गृहगं सोमस्य गच्छतं न वा उवेतन्म्रियसे नरिष्यसि देवागम् इदेशि पथिभिः सुगेभिः यत्र यन्ति सुकृतो नापि दुष्कृतः तत्र त्वादेवः सविता दधातु यदस्य पारे रजसः शुक्रं ज्योतिरजायत तन्नः पर्षदति द्विषः अग्ने वैश्वानरस्वाहा यस्माद्भीषावाशिष्ठाः ततो नो अभयं कृधि प्रजाभ्यः सर्पाभ्यो मृडा नमो रुद्राय मीढुषे यस्माद्भीषान्यशदः ततो नो अभयं कृधि प्रजाभ्यः सर्पाभ्यो मृडा नमो रुद्राय मीढुषे उदुस्रतिष्ठ प्रतितिष्ठ मारिषः मे मयि यज्ञं यजमानं चरीरिषः सुवर्गे लोके यजमानगं हि धेहि शन्न एधिद्विपदे शञ्चतुष्पदे यस्माद्भीषावेपिष्ठाः पलायिष्ठाः समज्ञास्थाः ततो नो अभयं कृधि प्रजाभ्यः सर्पाभ्यो मृडा नमो रुद्राय मीढुषे य इदमकः तस्मै नमः तस्मै स्वाहा न वा उवेतन्म्रियसे आशानां त्वा विश्वा आशाः यज्ञस्य हि स्थ ऋत्वियौ इन्द्राग्निचेतनस्य च हुताहुतस्य तृप्यतम् अहुतस्य हुतस्य च हुतस्य चाहुतस्य च अहुतस्य हुतस्य च इन्द्राग्नि अस्य सोमस्य वीतं पिबतं जुषेथा मा यजमानन्तमो विदत् मर्त्विजोमो इमाः प्रजाः मा यः सोममिमं पिबात् सगं सृष्टमुभयं कृतम् अनागसस्त्वा वयम् इन्द्रेण प्रेषिता उप वायुष्टे अस्त्वगं शभूः मित्रस्ते अस्त्वगं शभूः वरुणस्ते अस्त्वगं शभूः अपा अंक्षया ऋतस्य गर्भाः भुवनस्य गोपाश्येन अतिथयः पर्वतानां ककुभः प्रयुतो न पातारः
वग्नुनेन्द्रगृह्वयत घोषेणामीवागिश्चातयत युक्तास्तवहत देवाग्रावाण इन्दुरिन्द्र इत्यवादिषुः ऐन्द्रमचुच्यवुः परमस्य आः परावतः आस्मात् सधस्थात् ओरोरन्तरिक्षात् आसुभूतमसुषवुः ब्रह्मवर्चसं आसुषवुः समरे रक्षागुस्यवधिषुः अपहतं ब्रह्मज्यस्य वाक्चत्वापनश्च श्रीणीताम् प्राणश्चत्वापानश्च श्रीणीताम् चक्षुश्चत्वा श्रोत्रञ्च श्रीणीताम् दक्षश्चत्वा बलञ्च श्रीणीताम् ओजश्चत्वा सहश्च श्रीणीताम् आयुश्चत्वा जरा च श्रीणीताम् आत्मा चत्वा तनूश्च श्रीणीताम् श्रुतोऽसि श्रुतं कृतः श्रुतायत्वा श्रुतेभ्यस्त्वा यमिन्द्रमाहुर्वरुणं यमाहुः यं मित्रमाहुर्यमु सत्यमाहुः यो देवानां देवतमस्तपोजाः तस्मै त्वा तेभ्यस्त्वा मयित्यदिन्द्रियं महत् मयि दक्षो मयि क्रतुः मयि धायि सुवीर्यं त्रिषु घर्मो विभातु मे आकूत्या मनसा सह विराजा ज्योतिषा सह यज्ञेन पयसा सह तस्य दोहमशीमहि तस्य सुम्नमशीमहि तस्य भक्ष्यमशीमहि वाग्जुषाणा सोमस्य तृप्यतु मित्रो जनान् प्रसमित्र यस्मान्न जातः परो अन्यो अस्ति य आविवेश भुवनानि विश्वा प्रजापतिः प्रजया संविधानः त्रीणि ज्योतिगंषि स च ते स षोडशी एष ब्रह्माय ऋत्वियः इन्द्रो नाम श्रुतो गणे प्रते महे विदथे शगंसि शगं हरिः य ऋत्वियः प्रते वन्वे वनुषो हर्यतं मदम् इन्द्रो नाम घृतन्नयः हरिभिश्चारुतेतते श्रुतो गण आत्वातिशन्तु हरिवत्वसंज्ञिरः इन्द्राधिपतेऽधिपतिस्त्वं देवानामसि अधिपतिं माम् आयुष्मन्तं वर्चस्वन्तं मनुष्येषु कुरु इन्द्रश्च सम्राट् वरुणश्च राजा तौ ते भक्षं चक्रतुरग्र वाग्जुषाणा सोमस्य तृप्यतु औषेयपीतवसनामरविन्दनेत्रां पद्मद्वयाभयवरोद्यतपद्महस्ताम् उद्यर्चतार्कसदृशीं परमाङ्कसंस्थां ಧ್ಯಾಯೇದ್ವಿಧೀಶನುತಪಾದಯುಗಾಂ ಜನಿತ್ರೀಂ. ನಮಃ ಪದ್ಮಾವತಿ. ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕಲ್ಯಾಣೋತ್ಸವ ಕಾರ್ಯಕ್ರಮದಲ್ಲಿ ಮಂಗಳಕರವಾಗಿರತಕ್ಕಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ಪೂರ್ಣಗೊಳಿಸಿದ್ದಾರೆ ಅರ್ಚಕವರೇಣ್ಯರು. ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಇನ್ನೇನು ಸ್ವಾಮಿಯ ಕೈಯನ್ನು ಮುಟ್ಟಿಸಿ ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಕುರಳಿಗೆ ಆ ಮಾಂಗಲ್ಯವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡ್ತಾರೆ. ಇಂತಹ ಸರ್ವಶ್ರೇಷ್ಠವಾದಂತಹ ಉತ್ಸವದಲ್ಲಿ ಪಾಲ್ಗೊಳ್ಳುವ ಭಾಗ್ಯವನ್ನು ಶ್ರೀ ವೆಂಕಟೇಶ್ವರ ಭಕ್ತಿ ವಾಹಿನಿಯವರು ನಮ್ಮೆಲ್ಲರಿಗೆ ಕಲ್ಪಿಸಿಕೊಟ್ಟಿದ್ದಾರೆ. ಶುದ್ಧಿ ಪುಣ್ಯಾಹವಾಚನೆ ಕಾರ್ಯಕ್ರಮದಿಂದ ಆರಂಭಗೊಂಡಿರುವಂತಹದ್ದು. ಸ್ವಾಮಿಯ ಬಲಗೈಗೆ ಕಂಕಣಧಾರಣೆ, ಪದ್ಮಾವತಿ ಅಮ್ಮನವರ ಎಡಗೈಗೆ ಹಾಗೂ ಶ್ರೀನಿವಾಸ ದೇವರಿಗೆ ಯಜ್ಞೋಪವೀತವನ್ನು ಸಮರ್ಪಣೆ ಮಾಡಿ ಕನ್ಯಾದಾನ ಕೈಂಕರ್ಯವನ್ನು ನಡೆಸಿ ನಂತರ ವಿಶೇಷವಾದ ರೀತಿಯಲ್ಲಿ ಅಗ್ನಿಯ ಪ್ರತಿಷ್ಠೆಯನ್ನು ಮಾಡಿದಂಥವರಾಗಿ ಮಂಗಳಕರವಾದಂತಹ ಮಾಂಗಲ್ಯ ಪೂಜೆಯನ್ನು ನಡೆಸಿಕೊಡ್ತಾ ಇದ್ದಾರೆ. ಶುದ್ಧೋದಕದಿಂದ ಮಾಂಗಲ್ಯಗಳನ್ನು ಅಭಿಷೇಕಿಸಿದ್ದಾರೆ. ಅಭಿಷೇಕಿಸಿದ ನಂತರ ಕ್ಷೀರದಿಂದ ಅಭಿಷೇಕ, ಶುದ್ಧೋದಕದಿಂದ ಅಭಿಷೇಕ, ಹರಿದ್ರ ಜಲದಿಂದಲೂ ಕೂಡ ಅಭಿಷೇಕವನ್ನು ಆಚರಿಸಿ ಸ್ವಾಮಿಯ ಮುಂಭಾಗದಲ್ಲಿ ಹರಿವಾಣದ ಮೇಲೆ ಆ ತೆಂಗಿನಕಾಯಿಯ ಮೇಲೆ ಮಾಂಗಲ್ಯಗಳನ್ನಿರಿಸಿ ಅರಶಿಣ, ಕುಂಕುಮ, ಗಂಧ, ಪುಷ್ಪ, ಅಕ್ಷತೆ ಇವುಗಳನ್ನೆಲ್ಲವನ್ನು ಕೂಡ ಸಮರ್ಪಣೆ ಮಾಡಿದಂಥವರಾಗಿ
ಧೂಪ ದೀಪಾದಿಗಳನ್ನು ತೋರಿಸಿ ಪವಿತ್ರಗಂ ಸ್ವಾಮಿಗೆ ರಜಸೋ ಮಾಂಗಲ್ಯ ಧಾರಣೆ. ವಿಮಾನಃ ನಮಃ ಪುನಾತಿ ಪದ್ಮಾವತಿ. ದೇವಾನಾಂ ಭುವನಾನಿ ವಿಶ್ವ ದ್ಯಾವಾ ಪೃಥಿವೀ ಪಯಸಾ ಸಂವಿಧಾನೆ ಘೃತಂ ದುಹಾತೆ ಅಮೃತಂ ಪ್ರಪೀನೆ ಪವಿತ್ರಮರ್ಕೋ ರಜಸೋ ವಿಮಾನಃ ಪುನಾತಿ ದೇವಾನಾಂ ಭುವನಾನಿ ವಿಶ್ವ ಸುವರ್ಜ್ಯೋತಿರ್ಯಶೋ ಮಹತ್ ಅಶೀಮಹಿ ಗಾಧಮುತ ಪ್ರತಿಷ್ಠಾ ಉದಸ್ತಾಂ ಪ್ಸೀತ್ ಸವಿತಾ ಮಿತ್ರೋ ಅರ್ಯಮಾ ಸರ್ವಾನಮಿತ್ರಾನವಧೀದ್ಯುಗೇನ ಬೃಹಂತಂ ಮಾಮಕರದ್ವೀರವಂತಂ ತಥಂತರೇ ಶ್ರಯಸ್ವ ಸ್ವಾಹಾ ಪೃಥಿವ್ಯಾಂ ವಾಮದೇವ್ಯೇ ಶ್ರಯಸ್ವ ಸ್ವಾಹಾಂತರಿಕ್ಷೇ ಬೃಹತಿ ಶ್ರಯಸ್ವ ಸ್ವಾಹಾ ದಿವಿ ಬೃಹತಾತ್ವೋಪಸ್ತಬ್ನೋಮಿ ಬೃಹತಾತ್ವೋಪಸ್ತಬ್ನೋಮಿ ಆತ್ವಾದತೆ ಯಶಸೇ ವೀರ್ಯಾಯ ಚ ಅಸ್ಮಾಸ್ವಗ್ನಿಯಾಂ ಯೂಯಂ ದಧಾತೆ ಪ್ರಿಯಂ ಪಯಃ ಯಸ್ತೆ ದ್ರಪ್ಸೋ ಯಸ್ತ ಉದರ್ಶಃ ದೈವ್ಯಃ ಕೇತುರ್ವಿಶ್ವಂ ಭುವನಮ ವಿವೇಶ ಸಂಜ್ಞಾನಂ ವಿಜ್ಞಾನಂ ಪ್ರಜ್ಞಾನಂ ಜಾನದಭಿಜಾನತ್ ಸಂಕಲ್ಪಮಾನಂ ಪ್ರಕಲ್ಪಮಾನಮುಪಕಲ್ಪಮಾನಮುಪಕ್ಲುಪ್ತಂ ಕ್ಲುಪ್ತಂ ಶ್ರೇಯೋ ವಸೀಯ ಆಯತ್ ಸಂಭೂತಂ ಭೂತಂ ಚಿತ್ರಃ ಕೇತುಃ ಪ್ರಭಾ ನಾಭಾನ್ ಸಂಭಾನ್ ಜ್ಯೋತಿಷ್ಮಾಗಸ್ತೇಜಸ್ವಾನಾತಪದ್ಯಸ್ತಪನ್ನಧಿ ತಪನ್ ರೋಚನೋ ರೋಚಮಾನಃ ಶೋಭನಃ ಶೋಭಮಾನಃ ಕಲ್ಯಾಣಃ.
చౌవనమురాయలకు పెట్టని కోట పతి మదన సుఖ రాజ్యభారం ప్రజాపతేర్వర్తనిమనువర్తస్వ అనువీరైరనురాధ్యామగోభిః అన్వశ్వైరనుసర్పైరుపుష్టైః అనుప్రజయాన్వింద్రియేణ దేవానో యజ్ఞమృజుధానయంతు ప్రతిక్షత్రే ప్రతిష్ఠామి రాష్ట్రే ప్రత్యశ్వేషు ప్రతిష్ఠామి గోషు ప్రతిప్రజాయా ప్రతిష్ఠామి భవ్యే విశ్వమన్యాభివావృధే తదన్యస్యామధిశ్రితం దివే చ విశ్వకర్మణే పృథివ్యై చాకరన్నమః అస్కాంద్యౌః పృథివీం అస్కాందృషభో యువాగాః స్కన్నే మా విశ్వా భువనా స్కన్నో యజ్ఞః ప్రజనయతు అస్కానజని ప్రాజని ఆస్కన్నాజ్జాయతే వృషా స్కన్నాత్ ప్రజనిషీమహి ये देवा येषामिदं भागधेयं बभूव येषां प्रयाजा उतानुयाजाः इन्द्रज्येष्ठेभ्यो वरुणराजभ्यः अग्निहोतृभ्यो देवेभ्यः स्वाहा उतत्यानो दिवा मतिः अदितिरूत्यागमत् सा शन्ताचीमयस्करत् अपसृधः उतत्यादैव्याभिषजा शन्नस्करतो अश्विना यूयातामस्मद्रपः अपसृधः शमग्निरग्निभिस्करत् शन्नस्तपतु सूर्यः शंवातो वात्वरपाः अपसृधः तदित्पदन्न विचिकेत विद्वान् यन्मृतः पुनरप्येति जीवान् त्रिवृज्यद्भुवनस्य रथवृत् जीवो गर्भो न मृतः स जीवात् प्रत्यस्मै पिपीषते विश्वानि विदुषे भर अरङ्गमाय जग्मवे अपश्चाद्दघ्वने नरे इन्दुरिन्दुमवागात् इन्दोरिन्द्रोपात् तस्य त इन्दविन्द्रपीतस्य मधुमतः उपहूतस्योपहूतो भक्षयामि ब्रह्मप्रतिष्ठा मनसो ब्रह्मवाचः ब्रह्मयज्ञानागं हविषामाज्यस्य ॐ सप्तते अग्ने समिधः सप्तजिह्वा सप्तर्षयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयोनीरापृणस्वाघृतेन पूर्णाहुतिमुत्तमाञ्जुहोति सर्पं वै पूर्णाहुतिः सर्पमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा ఎటువంటి మోహ
ॐ